ओ मङ्गलाचरणं कुर्मः। विश्वाम् एव सवितर्तुरितानि परासु वा यद्भद्रं तन्न आसु वा। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। रौद्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवं तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या सम्प्रदाय गुरुभ्यो नमः ऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षट्त्रिंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् षट्त्रिंशे पाठे तत्र अस्माभिः आदौ तावत् सूत्रं पठितम् एजेः खश् इति। तस्य सूत्रस्य अर्थः दृष्टः। णिन्तात् एजेः खश् स्यात् अर्थात् तत्र णिजन्तः भवति यदा एज्रुकम्पने इति धातुः तदा तस्मात् खश् इति प्रत्ययः कर्तृर्थे भवति इति सूत्रस्य अर्थः पठितः। ततः जनमेजयः इत्येतस्य उदाहरणस्य सिद्ध्यर्थं तत्र जनम् एजयति इति विग्रहे जनम् इति उपपदे एज्र इति ण्यन्तात् धातोः एजि इति ण्यन्तात् धातोः खश् प्रत्यये जन जन एजय इति स्थिते अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण मुमागमः विहितः। अरुषः द्विषतः अजन्तस्य च मुमागमः स्यात् खिदन्ते उत्तरपदे इति अस्य सूत्रस्य अर्थः दृष्टः। न तु अव्ययस्य परन्तु अयं मुमागमः अव्ययस्य न भवति। ततः खशः शित्वात् शबादयः प्रत्ययाः तत्र भवन्ति। जनमे जयति जनम् एजयति इति अर्थे जनमे जयः इति प्रयोगः सिद्धः भवति इति अस्माभिः तत्र गते पाठे सिद्धिः कृता। तदनन्तरम् अस्माभिः वार्तिकं किञ्चन पठितुमारब्धम्। वातशुनि तिलशर्धेषु अजधेट् तुदजहातिभ्यः खशः उपसङ्ख्यानम् इति वार्तिकं तत्र अस्माभिः दृष्टम्। तत्र वात इति उपपदे अज इति धातोः खश् इति प्रत्ययः तत्र अस्माभिः विहितः। ततः अरुर्दुषितजन्तस्य मुम् इत्यनेन वात इति शब्दस्य मुमागमे सति वातमु अज वातमज ततः विभक्तिकार्ये कृते वातमजाः मृगाः इति उदाहरणं तत्र साधितम्। आम् ततः एतावान् विषयः अस्माभिः पठितः। इदानीम् अस्माभिः खित्यनव्ययस्य इति सूत्रं पठितमासीत् वा इतः अग्रे पठनीयमस्ति वा अथवा अस्य उदाहरणमेव द्रष्टव्यमस्ति। स्मरन्ति? महोदय, भवान् गतकक्षायाम् उक्तवान् शुनीन्धया इति शुनीन्धयति तत्र रूपसिद्धिः वक्ष्यामि इति उक्तवान् महोदय। अस्तु, इदं रूपसिद्धिः भवद्भिः वक्तव्या आदौ इति उक्तमासीत्। आम् आम् आम्
परन्तु खित्यनव्ययस् इति सूत्रं तु पठनीयमस्ति, अहं चिन्तयामि न आम् पठितमिति खलु। न न पठितम्। हा, आम् अस्तु अस्तु। तर्हि तर्हि तदेव तत्र शुनिं धयति इति अत्र विग्रहः भवति। नाम शुनि भवति डाग् स्त्रीलिङ्गे, विच्, कुति, कुतिया एतादृशाः तत्र शब्दाः अन्यासु भाषासु अपि वर्तन्ते। तर्हि शुनिन्धयः कः नाम लघुः कश्चन बालशुनकः एव, यः अधुना मातुः स्तन्यपानं कुर्वन्नेव अस्ति, सः शुनिन्धयः भवति। ततः शुनिन्धयति इति विग्रहे शुनी इति ईकारान्तः भवति शब्दः। शुनी इति उपपदे नाम कर्मण्युपपदे धेट् पाने इति धातोः, अत्र पश्यन्तु, वार्तिके द्वितीयम् उपपदं शुनि इति अस्ति, तत्र द्वितीयः धातुः धेट् इति अस्ति। अतः शुनि इति उपपदे धेट् इति धातोः तत्र एतेन वार्तिकेन एव, केन, वात शुनि तिलशर्धेष्वजधेट् तुदजहातिभ्यः खश उपसङ्ख्यानम् इत्यनेन एव वार्तिकेन तत्र खश् प्रत्ययः भवति। ऋकास्थितिः जायते शुनि, धे, धेटः टकारस्य इत्संज्ञा भवति। शुनि, धे, खश्, खशः अवशिष्यते अ, शुनि, धे, अ इति स्थिते ततः तत्र खशः अवशिष्टः खलु। एचो यवायावः इत्यनेन सूत्रेण धे इत्यत्र विद्यमानस्य एकारस्य अयादेशः। शुनि धय अ मेलनेन शुनि धय इति स्थितिः लभ्यते। शुनि धय इत्यस्याम् अवस्थायां शुनि एतस्मात् परे खिदन्तं यद् वर्तते तत् अस्ति धय इति। अतः अत्र इदानीम् अग्रिमं सूत्रम् अस्माभिः आरब्धव्यमासीत्। एवञ्च 37 पाठस्य अस्माकं क्रमे अधुना अत्र आरम्भः भवति। अस्तु, तर्हि तत्र सूत्रं शुनि धय इति स्थिते सूत्रमग्रे आरभ्यते। खित्यनव्ययस्य इति। अस्य सूत्रस्य पदपरिचयमादौ प्राप्तं। सूत्रे द्वे पदे स्तः। खिति सप्तमी विभक्तेः एकवचनान्तं भवति। खिति तत्रापि आदौ विग्रहः भवति। ख इत्यस्य सः खित्, तस्मिन् खिति एव। द्वितीयं पदं भवति अनव्ययस्य इति। न अव्ययम् अनव्ययम्, तस्य अनव्ययस्य, अत्रापि समासः अस्ति। यथा खिति इत्यत्र समासः अस्ति बहुव्रीहिः। ख इत्यस्य सः खित्, तस्मिन् खिति। अनव्ययस्य इत्यत्र कस्य समासः, टो बी सीन्, टिओ बी सीन्, किं वदति विजय महोदय भवति? विजय जी, विजय महोदय भवती शृण्वती अस्ति? अहं नावगतवान्। टॉप बी सीन् अर्थात् कृपया अन्म्यूट् कृत्वा वदतु, मया भवत्याः अभिप्रायः नावगतः। ध्वनिः, अच्छा, भवत्याः सविधे ध्वनिः नास्ति, मम ध्वनिः तु श्रूयते खलु। परन्तु
भवत्याः अहं तस्य वाक्यस्य अवगमनं न कर्तुं शक्नोमि यद् भवत्या उपरि प्रेषितं टाप् बी सीन्। ऐ काण्ट् अण्डर्स्टाण्ड् देट्। यदि भवती संस्कृतेन प्रेषयति चेत् अस्तु पश्यामः, अन्यथा वदतु। अस्तु। हा तर्हि I think the typo to be seen. To be seen. अच्छा, तत्र टैपो अस्ति। Stop typo. धन्यवादः। अच्छा, तर्हि का विवक्षा टु बी सीन् अर्थात् किमपि? चित् चित्तन्यव्ययस्य सूत्रं न पठितं टु बि अच्छा सीन् अच्छा, इति हा, अर्थः। एषः अभिप्रायः, नाम इत्यतः अग्रे पठनीयमस्ति। अस्तु अस्तु, धन्यवादः। तर्हि अग्रे। हा, तर्हि खिति इत्यत्र सप्तमीविभक्तेः एकवचनं, बहुव्रीहि च समासः, अनव्ययस्य इत्यत्र षष्ठीविभक्तेः एकवचनं, तत्र नै तत्पुरुषसमासः इत्युक्तं खलु। आम्, अत्र किं किम् अनुवर्तते इति द्रष्टव्यं। षष्ठाध्यायस्य एतत् सूत्रम् अस्ति। प्रकृते आदौ तु अधिकारचर्चां कुर्मः। अलुगु उत्तरपदे इत्यतः उत्तरपदे इत्यनुवर्तते। ततः एकं सूत्रमस्ति इतः पूर्वमष्टाध्याय्याम्, इको ह्रस्वो ञोगालवस्य, तस्मात् सूत्रात् ह्रस्वः इति अनुवर्तते। अतः सूत्रं, तस्य अर्थम् अधुना पश्यामः। सूत्रस्य अर्थम् अधुना पश्यामः। खिदन्ते परे, नाम यदा कश्चन खिदन्तः शब्दविशेषः परतः भवति तदा पूर्वपदस्य, नाम पूर्वपदं यद् भवति तस्य ह्रस्वः स्यात्, नाम तस्य ह्रस्वादेशः भवति। ततो मुम्, अनन्तरं मुम् इति आगमः भवति। यद्यपि ततो मुम् इति सूत्रार्थस्य भागः नास्ति, एषः सूत्रार्थस्य भागः नास्ति। एतत् प्रक्रियायाः, एषः तु प्रक्रियायाः भागः अस्ति। अतः भवन्तः अत्र ह्रस्वः स्यात् तदनन्तरं पूर्णविरामं स्थापयितुं शक्नुवन्ति। समीचीनम्। आम्, तर्हि प्रकृते का स्थितिः आसीत्? शुनि धय। शुनि धय इति अवस्थायां धय इति अस्ति उत्तरपदम्। समासे अन्तिमावयवः, अन्तिमावयवभूतः यः शब्दः भवति तस्य उत्तरपदम् इति व्यवहारः भवति। सुबन्तत्वमस्ति नास्ति, सुबन्तमस्ति तदापि, सुबन्तत्वं नास्ति तदा अपि। अतः धय इति अत्र उत्तरपदमस्ति। तस्मिन् उत्तरपदे पूर्वपदं किम् अस्ति? शुनि इति अस्ति, यत् कर्मपदमस्ति। तत्र अम् एतस्य लुक् भवति खलु, सुपो धातु प्रातिपदिकयोः इत्यनेन, अतः शुनि इति पूर्वपदमस्ति। अतः पूर्वपदस्य अत्र ह्रस्वः भवति। नाम शुनि इत्यत्र यः दीर्घः ईकारः, तस्य स्थाने ह्रस्वः इकारः जायते। अतः शुनि धय इति स्थितिः जायते। शुनि धय इति यदा जातं तदा अरुर्द्विषदजन्तस्य मुम्, अनेन सूत्रेण मुमागमः विधीयते। समीचीनं। मुमः म इति अवशिष्यते। शुनि म धय। ततः मकारस्य मौनस्वारः इत्यनेन अनुस्वारः, अनुस्वारस्य यै परसवर्णः इत्यनेन परसवर्णादेशः, शुनिन्धय इति रूपं तत्र सिद्धं भवति। नाम शुनिन्धय इति लभ्यते, ततः ऋत्वविसर्गादिकं कृत्वा शुनिन्धयः इति रूपं सिद्धं भवति। तर्हि भवन्तः अत्र कदाचित् चिन्तयेयुः यत् शुनि धय इति स्थिते ह्रस्वं कृत्वा पश्चात् मुमागमः किमर्थम्? शुनि इति ह्रस्वः अस्ति, शुनि इति दीर्घः अस्ति। दीर्घो वा भवतु ईकारः, ह्रस्वो वा भवतु इकारः, द्वयोः द्विविधयोः अपि इकारयोः स्थाने
द्विविधयोः अपि इकारयोः अच्त्वम् अस्ति एव खलु। यत् अरुर्दुषदजन्तस्य मुम् इत्येतस्य कृते अपेक्षितम्, अर्थात् अभिप्रायः एषः। शुनि इति दीर्घः ईकारः अस्ति, तदापि अरुर्दुषदजन्तस्य मुम् इत्यनेन मुमागमः भवितुमर्हति। ह्रस्वः इकारः अस्ति चेदपि अरुर्द्विषदजन्तस्य मुम् इत्यनेन मुमागमः भवितुमर्हति। तर्हि आदौ ह्रस्वं कृत्वा पश्चात् मुमागमः कथमिदम् इति चेत्, तत्र यदि मुमागमः पूर्वं स्यात् तर्हि पूर्वपदं यद् अस्ति तत्पदं तत्पदम् अजन्तं न भविष्यति। अजन्तता तस्य न भविष्यति। चिन्तयन्तु, शुनीधय इत्यत्र ह्रस्वकरणात् पूर्वम् अस्माभिः मुमागमः कृतः। ग्रन्थे मूले तु किम् उक्तं? ततो मुम्, नाम आदौ ह्रस्वः पश्चात् मुम्। चिन्तयन्तु, आदौ अस्माभिः तत्र मुमागमः कृतः, पश्चात् तत्र खित्यनव्ययसे इत्यनेन ह्रस्वः भवितुं नार्हति। किमर्थं नार्हति? यतोहि खित्यनव्ययसे इत्यत्र अनुवृत्त्या आगच्छति ह्रस्वः, एवं खलु। ह्रस्वः इति शब्दम् उच्चार्य यत्र ह्रस्वविधानं क्रियते, अथवा दीर्घशब्दमुच्चार्य यत्र दीर्घविधानं क्रियते, अथवा प्लुतशब्दमुच्चार्य यत्र प्लुतविधानं क्रियते, तत्र अचश्च इति परिभाषा उपस्थिता भवति। अचश्च इति परिभाषा किं कथयति? तत्र ह्रस्वदीर्घप्लुतशब्दैः यत्र अच्कार्यं विधीयते, तत्र ह्रस्वदीर्घप्लुताः तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते। अतः ह्रस्वः अत्र कस्यचन अचः एव भविष्यति। तत्रापि अलोन्त्यस्य इति परिभाषया शुनि इत्यत्र विद्यमानः यः अन्त्य, नाम सः अच् अन्तिमः भवेत्। शुनि इत्यत्र अच् द्वयमस्ति। शु इत्यत्र एकः उकारः, नि इत्यत्र अपरः ईकारः। सः अच् अन्तिमः एव भवेत्। मुमागमः यदि कृतः तर्हि अच् अन्तिमः न तिष्ठति। तर्हि तु अन्तिमः कः भविष्यति? मकारः भविष्यति। शुनि मु एवं भविष्यति। तर्हि ह्रस्वः कर्तुं न शक्यते। न शक्यते चेत् शुनीन्धयः इति दीर्घ ईकारयुक्तम् अनिष्टं रूपं भविष्यति। तत् न भवेत्। अतः अत्र मुमागमं प्रबाध्य आदौ ह्रस्वविधानं प्रवर्तते। अरुर्द्विषदजन्तस्य मुम् एतस्य बाधं कृत्वा आदौ ह्रस्वविधानं भवति। शुनि धय। तदनन्तरं मुम् भवितुमर्हति, यतः ह्रस्वे इकारे जाते खित्यनव्ययस्य इत्यस्य प्रवृत्तिः न भवति इति नास्ति। क्षन्तव्य, अरुर्द्विषदजन्तस्य मुम् इत्यस्य प्रवृत्तिः भवितुं नार्हति इति नास्ति, भवितुमर्हति एव। अतः शुनिन्धयः इति रूपं सिद्धं भवति। एषा मया काचित् सिद्धान्तचर्चा कृता। यदि आरम्भात् तत्र संज्ञाप्रकरणं परिभाषाप्रकरणं सम्यक्तया विचारितं स्यात् भवद्भिः कौमुद्यां काशिकायां वा, तर्हि अधुना मया या सिद्धान्तचर्चा कृता तस्याः अवगमनं भवतां जातं स्यात्। यदि न जातं तर्हि तावत् यथा सामान्यतया ग्रन्थे उक्तमस्ति तद्वत् तु भवन्तः अवगन्तुं शक्नुवन्ति एव। यत् खित्यनव्ययस्य इत्यनेन तत्र ह्रस्वः, अनन्तरम् अरुरुद्विषदन्तस्य इत्यनेन मुम्, तस्य अनुस्वारः परसवर्णादिकं कृत्वा शुनिन्धयः इति रूपं सिद्धं भवति इति। समीचीनम्। एवं शुनिन्धयः इत्येतस्य प्रयोगस्य सिद्धिः जायते। अस्मिन् विषये कोऽपि प्रश्नः अस्ति चेत् वदन्तु। अवगतं चेत् वयं तर्हि अग्रे गच्छामः। महोदय कृपया पुनः एकवारं वदति वा? हा, किं नावगतमिति वदतु।
अहं तु संज्ञाप्रकरणम् एतत् न जानामि, अतः एव किञ्चित् क्लेशः अनुभूतवती। तर्हि अ, तदेव तर्हि भवत्या अत्र बहुचिन्तनं न करणीयम्। अस्तु। भवत्या शुनि धयः इति स्थिते, शुनि धय इति स्थिते खित्यनव्ययस्य इत्यस्य सूत्रस्य अर्थं तु अवगतवती खलु। आम् आं महोदय। तर्हि किमपि नास्ति, क्षुनि धय इति स्थिते खित्यनव्ययस्य इत्यनेन सूत्रेण शुनि इत्यत्र दीर्घः ईकारः यः अस्ति तस्य ह्रस्वं करोतु, शुनि धय इति जायते। तदनन्तरं गते पाठे पठितं यद् अरुर्दिर्घजन्तस्य मम इति सूत्रं, तस्य अर्थः अवगतः खलु। मुम् अवगमः अस्ति, आगच्छति। मुमागमः भवति। हम्म, शुनि मु धय मकारस्य हम्म, मोनुस्वारः इत्यनेन अनुस्वारं करोतु, शुनिं धय। तदनन्तरम् अनुस्वारस्य परसवर्णः भवति, अनुस्वारस्य यै परसवर्णः इत्यनेन सूत्रेण तस्य स्थाने नकारः आगच्छति, शुनि शुनि न धय, शुनिन्धय, एवं रीत्या भवति। एतावदवगतं खलु। आम् आं महोदय। हा, अधुना एतावदेव पर्याप्तं, यतोहि अस्तु। मया यः सिद्धान्तः अधुना उक्तः तस्य अवगमनाय नाम तस्य यदि अहं बोधं कारयामि तर्हि मया इतोपि पञ्च-षट् अग्रिमाः कक्षाः तस्य प्रकरणस्य स्वीकरणीयः, यतः सः महान् विषयः भवति। यद्यपि यदा क्रमेण पठामः तदा तु अवगमनं गमनं जायते, परन्तु सः विषयः यदि न श्रुतः एतावता तर्हि तु तत्र अधुना सम्भवः नास्ति सर्वस्यापि विषयस्य अवगमनाय। संज्ञा तत्र व्याकरणे व्याकरणस्य आधारभूतं भवति एतत् प्रकरणद्वयं, संज्ञाप्रकरणं परिभाषाप्रकरणं। तत्र विशेषेण यत्नः अपेक्षितः भवति। नाम तत्र एकैकोऽपि विषयः अत्यन्तं परिश्रमेण यावता सम्यक् न अवगम्यते तावत्पर्यन्तं सः एकैकोऽपि विषयः अस्माभिः अवगन्तव्यः भवति। यतोहि सर्वम् आधारभूतं तदेव अस्ति। हा, तत्प्रकरणद्वयं यदि सम्यक् कण्ठस्थीकृत्यापि अवगमनमपि तस्य अस्ति यदि, तर्हि तु अग्रे व्याकरणं सर्वमपि क्रीडा एव, नाम तथा सरलं भवति। परन्तु तत्प्रकरणद्वयं सम्यक् यदि न पठितं तर्हि तु सामान्यतया उपरिष्टात् उपरिष्टात् किञ्चित् उदाहरणे सूत्रस्य प्रवृत्तिः एतावत्तु अवगन्तुं शक्नुमः, परन्तु सिद्धान्तपूर्वकतया चर्चा तदा न शक्यते। अतः तत्प्रकरणद्वयायापि भवन्तः यत्नं कर्तुं शक्नुवन्ति। मम तेषां तत्प्रकरणद्वयस्यापि ध्वनिमुद्राणि मुद्रणानि उपलब्धानि सन्ति, तत्र आरम्भात् अपि कक्षा चलति अन्यत्र। अतः तत्रापि भवन्तः यदि इच्छन्ति आगन्तुं शक्नुवन्ति। एवमस्ति। अस्तु, अग्रे पश्यामः। धन्यवादः महोदय। हा, अग्रिमम् उदाहरणम्, अग्रिमम् उपपदम् अस्ति सूत्रे तिल, सूत्रे न तत्र व्याकरणे। प्रक्रिया सर्वं जानाति चेदेव क्रीडा भवति। प्रक्रिया नाम सिद्धान्तः प्रक्रिया इत्यनयोः द्वयोः कश्चन अन्योन्याश्रय इव भवति। नाम सिद्धान्तं विना प्रक्रिया न चलति, प्रक्रियां विना सिद्धान्तः न चलति। अतः उभयोः ज्ञानम् अपेक्षितं भवति, उभयोः आश्रयः अस्माभिः स्वीकरणीयः भवति। अत्यन्तं तत्र बालस्तरीया प्रक्रिया तु तत्र तु कदाचित् सिद्धान्तः नापि अपेक्षितः। रामरूपस्य सिद्धीकरणे रामशब्दात् सुप्रत्ययः, ऋत्वं विसर्गः इत्यादिकं रामः इति सिद्धम्, सः तु भिन्नः विषयः। परन्तु यदि किञ्चित् यदा प्रश्नः भवति एतत् एवं कथं न, तस्य सूत्रस्य प्रवृत्तिः कुतः न, तदा तत्र सिद्धान्तः अपेक्षितः भवति। अस्तु, अग्रे तिलन्तुदः इति उदाहरणम् अस्ति। हा, तर्हि अग्रिमम् उपपदं तिल, वार्तिके अग्रिमः धातुः तुदा इति वर्तते। तुद व्यथने इति भवति धातुः कश्चन, तुदादिगणस्य प्रथमः एव धातुः प्रसिद्धः। तुदति तुदतः तुदन्ति इत्यादीनि रूपाणि भवन्ति। तर्हि तिलान् तुदति नाम
तिलाः ये भवन्ति तान् तिलान् तत्र यन्त्रविशेषे संस्थाप्य तेषां निष्पीडनं करोति तदा तेभ्यः तैलं निर्गच्छति खलु। अतः एतादृशं कर्म यः करोति सः तिलन्तुदः भवति। तर्हि तिल इति उपपदे तुद् इति धातोः तत्र खश् प्रत्ययः भवति। एवं खलु केन वात शुनि तिल इत्यादि वार्तिकेन का स्थितिः जायते तिल तुद् खश् खशः अवशिष्यते। हाँ तिल तुद अ इदानीं प्रकृते विकरणप्रत्ययः अपि आगच्छति कः शप् परन्तु शपं प्रपाद्य श प्रवर्तते कः श तुदादिभ्यः शः इत्यनेन एवं खलु। तर्हि का स्थितिः जायते तिल तुद् श खश् श एतस्यापि अ अवशिष्यते खश् एतस्यापि अ अवशिष्यते। का स्थितिः जाता तिल तुद् अ अ इदानीम् अत्र वस्तुतः विकरणप्रत्ययः श इति किमर्थमपेक्षितः अथवा आगतः परन्तु किमर्थमपेक्षितः इति चेत् सार्वधातुकार्धधातुकयोः इत्यनेन तुद् इत्यत्र विद्यमानस्य उकारस्य गुणः प्राप्नोति। तथा चेत् उकारस्य ओकारस्य सति तिलन्तोदः इति अनिष्टं रूपं भवेत्। अतः गुणस्य बाधः अत्र भवति केन ङिति च इत्यनेन सूत्रेण ङिति च इत्यनेन गुणस्य निषेधः यदि करणीयः तर्हि कित्वा ङित्वा गित्वा परतः अपेक्षितः भवति। एषः प्रत्ययः यः अस्ति श इति तुदादिगणीयः सः ङित् भवति। कथं केन सूत्रेण इति चेत् सार्वधातुकमपित् अपित् सार्वधातुकं ङितवत् स्यात् इति तस्य अर्थः। अतः श एतस्य ङित्वं भवति अतः ङिति च इति प्रवर्तते अतः लघूपदगुणः न भवति तुद् इत्यत्र विद्यमानः उकारः यथा अस्ति तथैव तिष्ठति। समीचीनम्। एवं तर्हि तिला तुद् अ अ इति स्थिते तत्र अतो गुणे इत्यनेन पररूपं भवति। द्वयोः अकारयोः स्थाने अकारः एव भवति। का स्थितिः जायते तिला तुदा। अधुना अत्र अरुर्द्विषदजन्तस्य मुम् इत्यनेन सूत्रेण मुमागमः भवति अनुस्वारः भवति परसवर्णं भवति तिलन्तुदः इति रूपं सिद्धं भवति। स्पष्टम्। भवन्तः कदाचित् यदि स्वयं तैलस्य निर्माणं कारयन्ति तदा नगरे अथवा अस्माकं गृहस्य समीपे यन्त्रालयः भवति। हिंदी में बोलते हैं तेल पिड़ाई की मशीन। नाम तत्र सर्षपधान्यं वा तिलधान्यं वा कोकोनेट् यद्भवति तस्य वा पीडनं क्रियते यन्त्रे तैलम् आगच्छति। तर्हि तिलान् यः पीडयति जनः सः तिलन्तुदः भवति। समीचीनम्। हा अवगतं चेत् अग्रिमम् उदाहरणं पश्यामः वा किं वदन्ति लक्ष्मणन् जी। आमाचार्य हा अग्रे सरामः। हा अग्रे उदाहरणमस्ति श्रद्धञ्जहाः माषः। तत्र
अग्रिमम् उपपदम् अस्ति वार्तिके शर्ध अन्तिमं च अस्ति खलु शर्धेषु शर्ध अन्तिमः च धातुः अस्ति जहाति अर्थात् अत्र हा इति धातुः भवति ओहाक् त्यागे इति धातुः भवति तर्हि उदाहरणं साधनीयमस्ति शर्धं जहाः इति अस्य अर्थं कथयति शर्धः अपानशब्दः कदाचित् किमपि तथा विपरीतः आहारः स्वीकृतः तेन उदरे गैस्ट्रिक जायते अतः अपानवायुं त्यजति कश्चन हिंदी में बोलते हैं पाद मारना तर्हि माषाः तादृशाः भवन्ति यदि अधिकान् माषान् कोऽपि खादति तर्हि स पुनः पुनः अपानवायुं त्यजति तर्हि ये माषाः तादृशाः भवन्ति येषां खादनेन शर्धस्य त्यागः जायते शर्धः नाम कः अपानशब्दः अपानवायुत्यागसमये यः शब्दः जायते कुत्सितः शब्दः सः शर्धः भवति तर्हि अत्र शर्धञ्जहाः इति रूपम् अस्माभिः साधनीयमस्ति तदेव तञ्जहति नाम तस्य त्यागं कारयन्ति ये माषाः जहति इति बहुवचने अस्ति जहाति जहीतः जहति एवं रूपाणि भवन्ति तादृशाः माषाः शर्धञ्जहाः भवन्ति तर्हि अत्र शर्ध इति उपपदे हा इति धातुः जुहोत्यादिगणीयः एषः धातुः भवति हा इति धातोः तत्र खश् प्रत्ययः भवति खशः अ अवशिष्यते का स्थितिः जाता शर्ध हा अ खशः अ अवशिष्टम् इत्युक्तं खलु ततः खशः सार्वधातुकसंज्ञा तु अस्ति एव अतः कर्तरिशप् इत्यनेन शप् भवति शर्ध हा अ अ प्रथमः अ शप् अस्ति लिखन्तः स्युः इति चिन्तयामि ततः प्रकृते शपः श्लुः भवति जुहोत्यादिभ्यः श्लुः इति पठितं स्यात् श्रुतं स्यात् कदाचित् श्लुः नाम एकप्रकारेण अदर्शनमेव लोपः एव अतः शर्ध हा अ यतः शपः अ तु लुप्तः इदानीं खशः अ अवशिष्टः अस्ति ततः जुहोत्यादिगणे यदि परिचयः किञ्चिदस्ति धातोः द्वित्वं भवति श्लौ इत्यनेन सूत्रेण अतः द्वित्वं भवति शार्ध हा हा अ समीचीनं तदनन्तरं अभ्यासस्य ह्रस्वः भवति ह्रस्वः इत्यनेन शार्ध ह हा अ पुनः तत्र आम् किं जायते नाम कुहुश्चुः इत्यनेन अभ्यासस्य चुत्वं भवति नाम हकारस्य स्थाने जकारः आगच्छति शर्ध जह अ अस्यां स्थितौ ततः अकस्सवर्णदीर्घ इत्यनेन सवर्णदीर्घः भवति शर्ध जहा इति जायते समीचीनं शर्ध जहा इति स्थिते आकारः दीर्घः आकारः अस्ति अन्ते शर्ध जहा इति स्थिते खिदन्तं पदम् अस्ति जहा खश् अस्ति अन्ते अतः अरुर्दुषितजन्तस्य मुम् इत्यनेन सूत्रेण शार्ध एतस्य मुमागमः भवति शार्ध मु जहा मकारस्य अनुस्वारः अनुस्वारस्य यै परसवर्णः इत्यनेन अनुस्वारस्य ञ इति परसवर्णः शर्धञ्जहा ततः विश्वपा विश्वपौ विश्वपाः एवं रूपाणि यथा भवन्ति खलु आकारान्तपुल्लिङ्गशब्दस्य तद्वत् शर्धञ्जहाः शर्धञ्जहौ शर्धञ्जहाः
आकारान्तानाम् एकवचने बहुवचने च समानमेव रूपं भवति। अत्र तु शाकल्यलोपकारणात् विसर्गः न श्रूयते। सम्यक्। अतः शर्धञ्जहाः माषाः एवं बहुवचने अत्र रूपं सिद्धं भवति। सम्यक्। इति उदाहरणस्य सामान्या चर्चा रूपसिद्धिः। अत्र किञ्चित् सिद्धान्तचर्चा अस्ति। सा सिद्धान्तचर्चा श्रोतव्या अस्ति। यदि अवगतम् एतावता अवगतं चेत्, नावगतं चेत् प्रष्टुमर्हन्ति, अन्यथा वयम् इदानीं सिद्धान्तं प्रविशन्तः स्मः। कः सन्देशः? तर्हि पश्यन्तु, कः अर्थः उक्तः? शर्धः अपानः, अपानशब्दः तं जहति। जहति नाम त्यजन्ति इति। जहति नाम त्यजन्ति इति अर्थः अस्ति। जहाति त्यजति इत्यर्थः, नाम छोड़ता है अपान वायु। जहीतः दो लोग छोड़ दें। ठीक है, अपान वायु। यद्यपि अपान वायु का प्रसंग नहीं है यहाँ पर, सॉरी, अपान वायु अत्र प्रसंगवशात् आगतम् अस्ति। कदाचित् भवन्तः जहाति इत्यनेन एतद् नावगच्छन्तु कि जहाति एतेन अपान वायुं त्यजति इति अर्थः। न न, तथा न। किमपि जहाति न, यथा गच्छति, कुत्रापि गच्छति, ग्रामं गच्छति, शालां गच्छति, वैद्यालयं गच्छति, विद्यालयं गच्छति, किमपि तदेव जहति, किमपि जहति। हम्म? दुर्व्यसनं जहति, पापं जहति, कुछ भी छोड़ता है। अत्र शर्धस्य प्रसङ्गः अस्ति, अतः शर्धं जहति। अतः इदानीं पूर्वपक्षः अत्र ध्यानेन श्रोतव्यः। शर्धः अपानशब्दः तं जहति। जहति इति तु को अर्थः? नाम त्यजन्ति इति अर्थः अस्ति। तर्हि शर्धञ्जहाः एतस्य अर्थः कः भविष्यति? शर्धञ्जहाः माषाः एतस्य अर्थः कः भविष्यति? यत् माषाः सन्ति ये, ते शर्धं जहन्ति, तथा संभवति वा? माषाः नाम उड़द की दाल, हिंदी में बोलते हैं। कन्नडे उद्दिन वेळे, अ, तमिले मलयाली मध्ये च अहं न जानामि। अस्तु, तर्हि माषाः, माषाः कथं तत्र अपानवायुं त्यक्तुं शक्नुवन्ति? चिन्तयन्तु। माषाणां तु मानवशरीरं नास्ति खलु, तत्तु धान्यम् अस्ति। धान्यं, धान्यभूताः माषाः अपानवायुं कथं त्यक्तुं शक्नुवन्ति? अतः जहति इति प्रयोगः कथम् उच्यते? जहति अत्र बहुवचनमस्ति। अत्र अन्तादेशः न भवति, पठन्ति इति वत्। तर्हि अत्र उच्यते, समाधानम् उच्यते, सत्यं भोः, माषाः अपानवायुं त्यक्तुं न शक्नुवन्ति, परन्तु माषाः अपानवायोः त्यागं कारयितुं शक्नुवन्ति। नाम यः खादति तस्य गेस्ट्रिक् यदा भविष्यति, तदनन्तरं सः अपानवायुं त्यक्तुं शक्ष्यति। एवं खलु। अतः अत्र उच्यते जहातिः अन्तर्भावितण्यर्थः, एतदवगन्तव्यमस्ति। नाम जहातिः अर्थात वो हाक त्यागे, जिसका हा बचता है और जिसके रूप चलते हैं, जहाति जहीतः जहति। इति धातुः प्रकृते अन्तर्भावितण्यर्थः अस्ति। अन्तर्भावितः णिचः अर्थः, ण्यर्थः यस्य, सः अन्तर्भावितण्यर्थो भवति। अर्थात् एतत् सरलीकृत्य वदामि। कदाचित् एवमपि भवति यत् णिच् प्रत्ययः न कृतः अस्ति, तदा अपि तस्य अर्थः धातोः अन्तः एव समाहितः भवति। यथा कदाचित् पठति अस्ति प्रयोगः, कः धातुः? पठ धातुः। तर्हि प्रयोगवशात् सन्दर्भानुसारञ्च कदाचित् पठति एतेनैव पाठयति इत्यस्यापि अर्थः सम्भवति।
तादृशः धातुः उच्यते अन्तर्भावितण्यर्थः। अर्थात् तत्र णिचः अर्थः तस्य धातोः अन्तः एव समाहितः भवति, सर्वत्र न भवति, शिष्टप्रयोगानुसारं भवति। एवमेव अन्तर्जहाः इत्यत्र यः जह धातु क्षन्तव्यः हा धातुः यः प्रयुक्तः अस्ति, तस्मिन् धातौ अत्र णिचः अर्थः अन्तर्भूतः अस्ति इति मन्यते। अतः प्रकृते शर्धञ्जहाः एतस्य अर्थः भवति तादृशाः माशाः ये अपानवायोः त्यागं कारयन्ति इति। यदा माशाः अपानवायुं त्यजेयुः इति सम्भवः नास्ति खलु। माशान् भुक्तवान् यः सः अपानवायुं त्यजति, अतः तस्मात् अपानवायुं एते त्याजयन्ति अथवा तस्य त्यागं कारयन्ति एते माशाः। अतः अत्र अन्तर्भावितः णिचः अर्थः अस्ति इति भावः। सम्यक्। अन्यथा शर्दञ्जहाः माशा इत्यस्य प्रयोगस्य सङ्गतिः न भवति खलु। यदि णिच् स्यात् तत्र वस्तुतः णिच् स्यात् तर्हि तु हा धातुः पुगागमः स्यात्, हा धातुः आकारान्तः, स च उदाहरणेऽपि श्रूयेत। एवं खलु। अर्ति ह्रीव्ली रीक्णु ईक्ष्मा यातां पुङ्नौ एतेन पुगागमः भवति। यथा तत्र क्रीणाति क्रापयति, पुक् अस्ति तत्र। ददाति दापयति, प इति यत्र श्रूयते तत्र पु अस्ति। एवं जहाति हापयति तत्र पु इति पुक् इति भवति। एवं खलु। अतः प्रकृते णिच् नास्ति चेदपि णिचः अर्थः धातौ एव अन्तर्भूतः अस्ति इति मन्यते प्रयोगवशात्। एषः अपि सिद्धान्तः अस्ति अन्तर्भावित, परन्तु सर्वेपि अन्तर्भावितानि अर्थाः अन्तर्भावितानि अर्थाः धातवः भवितुमर्हन्ति इति न। एतत् प्रयोगानुसारं भवति, लक्ष्यानुरोधेन भवति। यदि केनचन शिष्टेन तादृशः प्रयोगः कृतः अस्ति तत्र च णिजर्थः एव गम्यते परन्तु णिच् नास्ति, तदा एव तत्र वयं सङ्गतिम् एवं वक्तुं शक्नुमः इति भावः। अवगतं वा? अस्तु। अवगतं चेत् कोऽपि प्रश्नः अपि यदि नास्ति तर्हि अद्यतनपाठः एतावान् पर्याप्तः। मङ्गलाचरणं कुर्मः। अग्रिमे पाठे अग्रिमं सूत्रमादाय मिलामः। श्रौत्रार्हन्ति चणैर्मुण्णैर्महर्षिभिरहृदिवन् तोष्टुयमानोऽप्यगुणो विभुर्विजयते तराम्। पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकृतिभ्यो नमऋषिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः एवं च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्य अस्माकं क्रमे एषः 37 पाठः सम्पन्नतां गतः। अग्रिमे पाठे अग्रिमं सूत्रमादाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः।